भारतेभ्यो नमो नमः। भारतस्य संविधानं उद्देशिका, वयं भारतस्य जनाः। भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं, तस्य समस्तान् नागरिकांश्च सामाजिकम् आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्तेः आस्थाया धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठाया अवसरस्य च समतां प्रापयितुं, तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च सुनिष्ठायिकां बन्धुतां वर्धयितुं कृतदृढसङ्कल्पा अस्याम् अस्मदीयायां संविधानसभायाम् अध्यक्षीये आत्मार्थिक